गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिविस्सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। अदशेकषष्टितमः सर्गः। ततो जाम्बवतो वाक्यमगृह्णन्तवनौकसः अंगदप्रमुखा वीरा अनूमांश्च महाकपिः। ततो जाम्बवतो वाक्यमगृह्णन्तवनौकसः अंगदप्रमुखा वीरा अनूमांश्च महाकपिः। प्रीतिमन्तस्ततः सर्वे वायुपुत्रपुरःसराः महेन्द्राद्रिं परित्यज्य पुप्लुः प्रवगर्षभाः। मेरुगन्धरसङ्काशा मत्ता इव महागजाः चादयन्त इवाकाशं महाकाया महाबलाः। सवाज्यमानं भूतैस्तमात्मवन्तं महाबलम् हनुमन्तं महावेगं वहन्त इव दृष्टिभिः। राघवे चार्धनिर्वृत्तिं कर्तुं च परमयशः समाधाय समृद्धार्धाः कर्मसिद्धिभिरुन्नताः। प्रयाख्यानोन्मुखाः सर्वे युद्धाभिनन्दिनः सर्वे रामप्रतीकारे निश्चितार्धा मनस्विनः। प्लवमानाकमाप्लुत्य ततस्ते काननौकसः नन्दनोपममासे दुर्वनं द्रुमलतायुतं यत्तन्मधुवनन्नाम सुग्रीवस्याभिरक्षितम् अदृश्यं सर्वभूतानां सर्वभूतमनोहरम् यद्रक्षति महावीर्यः सदा दधिमुखः कपिः। मातुलः कपिमुख्यस्य सुग्रीवस्य महात्मनः ते तद्वनमुपागम्य बभूवुः परमोत्कटाः। वानरा वानरेन्द्रस्य मनः कान्ततमं महत् ततस्ते वानरा हृष्टा दृष्ट्वा मधुवनं महत्। कुमारमभ्ययाचन्त मधूनि मधुपिङ्गलाः ततः कुमारस्तान् वृद्धान् जाम्बवत्प्रमुखान् कपीन् अनुमान्य ददौ तेषां निसर्गं मधुभक्षणे। ततश्चानुमता सर्वे सम्प्रहृष्टा वनौकसः मुदिता प्रेरितश्चापि प्रनृत्यन्तो भवंस्ततः। गायन्ति केचित् प्रणमन्ति केचिन् नृत्यन्ति केचित् प्रहसन्ति केचित् प्रतन्ति पतन्ति केचिद्विचरन्ति केचित् प्लवन्ति केचित् प्रलपन्ति केचित् परस्परं केचिदुपाश्रयन्ते परस्परं केचिदुपाक्रमन्ते परस्परं केचिदुपब्रुवन्ते परस्परं केचिदुपारमन्ते। द्रुमाद्रुमं केचिदभिद्रवन्ते क्षितौ नगाघ्रान् निपतन्ति केचित् महीतलात् केचिदुदीर्घ्नवेगा महाद्रुमाग्राण्यभिसन्तपन्ति महाद्रुमाग्राण्यभिसम्पतन्ति। गायन्त्यमन्यप्रहसन्नुपैति असन्तमन्यप्ररुदन्नपैति गायन्तमन्यप्रहसन्नुपैति हसन्तमन्यप्ररुदन्नुपैति रुदन्तमन्युप्रणदन्नुपैति नुदन्तमन्युप्रणदन्नुपैति
प्रणुदन्नुपैति समाकुलं तत्कपि सैन्यमासीन्मधुप्रपाणोत्कटसत्त्वचेष्टम् न चात्र कच्चिन्न बभूव मत्तो न चात्र कच्चिन्न बभूव तृप्तः ततो वनं तैः परिभज्यमानं द्रुमां च विद्यं सितपुत्रपुष्पाणम् समीक्ष्य कोपाद्दधिवक्त्रनामा निवारयामास कपिंस्तान् स तैः प्रवृद्धैः परिभस्यमानो वनस्य गोप्ता हरिवीरवृद्धः चकार भूयो मतिमुग्रतेजा वनस्य रक्षां प्रतिवानरेभ्यः उवाच कांचित् परुषाणि दृष्टमसक्तमन्यां च तलैर्जगानाम् समेत्य कैश्चित् कलहं चकार तदैव साम्नोपजगामकांश्चित् सतैर्मधाः सम्परिवार्यवाक्यैर्बलाच्च तेन प्रतिवार्यमाणैः प्रदर्शितस्त्यक्तभयः समेत्य प्रहृष्यते चाप्यनवेक्ष्य दोषम् नैकैस्तु दन्तो दशनैर्दशन्तस्थलैश्च पादैश्च समापयन्तः मदात् कपिन्तं कपयः समग्रा महावनं निर्विषयं च चक्रुः नकैस्तु दन्तो दशनैर्दशन्तस्थलैश्च पादैश्च समापयन्तः मदात् कपिन्तं कमयः समग्रा महावनर्निर्विषयं च चक्रुः इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 61तमः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। आदद्विषष्टितसमं द्विषष्टितमः सर्गः आदद्विषष्टितमः सर्गः तानुवाच हरिश्रेष्ठो हनुमान् वानरर्षभः अव्यग्रमनसो यूयं मधुसेवत वानराः तानुवाच हरिश्रेष्ठो हनुमान् वानरर्षभः अव्यग्रमनसो यूयं मधुसेवत वानराः अहमावारयिष्यामि युष्माकं परिपन्थिनः श्रुत्वा हनुमतो वाक्यं हरीणां प्रवरोऽङ्गदः प्रत्युवाच प्रसन्नात्मा पिबन्तु हरयो मधु अवश्यं कृतकार्यस्य वाक्यं हनुमतो मया अकार्यमपि कर्तव्यं किमङ्गपुनरीदृशम् अंगदस्य मुखात् श्रुत्वा वचनं वानरर्षभाः साधु साध्विति संहृष्टा वानरा प्रत्यपूजयन् पूजयित्वां गदं सर्वे वानरा वानरर्षभं जग्मुर्मधुवनं यत्र नदीवेगा इव धृतं ते प्रविष्टा मधुवनं पालानाक्रम्य वीरतवीर्यतः अतिसर्गाश्च पटवो दृष्ट्वा श्रुत्वा च मैथिलीं पपुः सर्वे मधु तदा रसवत्फलमाददुः उत्पत्ति च ततः सर्वे वनपालान् समागतान् ताडयन्ति स्म शतसक्तान् मधुवने तदा मधूनि द्रोणमात्राणि बहुभिः परिगृह्यते पिबन्ति सहिताः सर्वे निघ्नन्ति स्म तथा परे केचित् पीत्वापविध्यन्ति मधूनि मधुपिङ्गलाः मधुच्छिष्टेन केचिच्च जग्नुरन्योन्यमुत्कटाः अपरे वृक्षमूले तु शाकां गृह्य व्यवस्थिताः अत्यद्धञ्च मदग्लानाः पर्णान्यास्तीर्यशेरते उन्मत्तभूता प्लवगा मधुमत्ताश्च हृष्टवतु क्षिपन्ति च तदान्योन्यं स्थलन्ति च तदा परे केचित् क्ष्वेलां प्रकुर्वन्ति केचित् कूजन्ति हृष्टवतु हरयो मधुना मत्ताः केचित् सुप्ता महीतले कृत्वा केचिद्दसन्त्यन्ये केचित् कुर्वन्ति चेतरत्
कृत्वा केचिद्वदन्त्यन्ये केचिद्बुध्यन्ति चेतरत् येऽप्यत्र मधुपाला स्युः प्रेष्यादधिमुखस्य तु तेऽपि तैर्वानरैर्भीमैः प्रतिषिद्धा दिशो गताः जानुभिस्तु प्रकृष्टाश्च देवमार्गं च दर्शिताः अब्रुवन् परमोद्विग्ना गत्वा दधिमुखं वचः हनुमता दत्तवरैर्मतं मधुमणं बलात् हनुमता दत्तवरैर्हतं मधुवनं बलात् वयं च जानुविकृष्टा देवमार्गं च दर्शिताः ततो दधिमुखक्रुद्धो वनवस्तत्र वानरः हतं मधुवनं श्रुत्वा हतं मधुवनं श्रुत्वा सान्त्वयामास तान् हरीन् इहागच्छत गच्छामो वानरान् बलदर्पितान् बलेन वारयिष्यामो मधुभक्षयतो वयं श्रुत्वा दधिमुखस्येदं वचनं वानरर्षभाः पुनर्वीरा मधुवनं तेनैव सहसा ययुः मध्ये चैषां दधिमुखः प्रगृह्य तरसा तरुं समभ्यदावद्वेगेन ते च सर्वे प्लवङ्गमाः ते शिलापादपांश्चापि पर्वतांश्चापि वानराः गृहीत्वाभ्यगमन् कृत्वा ये यत्र ते कपिकुञ्जराः ते स्वामि वचनं वीरा हृदयेष्वसज्जयत् त्वरया ह्यभ्यदावन्तसालतालशिलायुधाः वृक्षस्तांश्च तलश्चां च वानरान् बलदर्पितान् अभ्यक्रामंस्ततो वीराः पालास्तत्र सहस्रशः अदृष्ट्वा दधिमुखं क्रुद्धं वानरपुङ्गवाः अभ्यदावन्तवेगेन हनुमत्प्रमुखास्तथा तं सवृक्षं महाबाहुमापतन्तं महाबलम् आर्यकं प्राहरत्तत्र बाहुभ्यां कुपितोऽङ्गदः मदान्धश्च न वेदैनमार्यकोऽयं ममेति सः अदैनं निष्पिपेशासु वेगवद्वसुधातले सभग्नबाहुरुभुजो विह्वलः सोनितोक्षितः मुमोह सहसा वीरो मुहूर्तं कपिकुञ्जरः ससमास्वस्य सहसा संक्रुद्धो राजमातुलः वानरान् वारयामास दण्डेन मधुमोहितान् सदा कथञ्चिद्विमुक्तस्तैर्वानरैर्वानरर्षभः उवाचैकान्तमाश्रित्य वृत्यान् स्वान् समुपागतान् एते तिष्ठन्तु गच्छामो भर्तानो यत्र वानरः सुग्रीवो विपुलग्रीवः सह रामेण तिष्ठति सर्वं चैवाङ्गदे दोषं श्रावयिष्यामि पार्थिवे अमर्षि वचनं श्रुत्वा घातयिष्यति वानरान् इष्टं मधुवनं हेतः सुग्रीवस्य महात्मनः पितृपैतामहं दिव्यं देवैरपि दुरासदम् स वानराणिमान् सर्वान् मधुलुब्धान् गतायुषः घातयिष्यति दण्डेन सुग्रीवः सुहृज्जनान् वध्याह्येते दुरात्मानो नृपाज्ञापरिभाविनः अमर्षप्रभवो रोषः सबलो नो भविष्यति एवमुक्ता दधिमुखो वनपालान् महाबलः जगाम सहसोत्पत्य वनपालैः समन्वितः निमेषान्तरमात्रेण स हि प्राप्तो वनालयः सहस्रांशु सुतो धीमान् सुग्रीवो यत्र वानरः रामं च लक्ष्मणं चैव दृष्ट्वा सुग्रीवमेव च समप्रतिष्ठां जगतीमाकाशान्निपपातः सन्निपत्य महावीर्यः सर्वस्तैः परिवारितः हरिर्दधिमुखैः पालैः पालानां परमेश्वरः
सदीनवदनो भूत्वा कृत्वा शिरसि चाञ्जलिं सुग्रीवस्य शुभौ मूर्ध्ना चरणौ प्रत्यपीडयत् सदीनवदनो भूत्वा कृत्वा शिरसि चाञ्जलिं सुग्रीवस्य शुभौ मूर्ध्ना चरणौ प्रत्यपीडयत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 62तमः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। अदत्रिषष्टितमः सर्गः। ततो मूर्ध्ना निपतितं वानरं वानरऋषभः दृष्ट्यैवोद्विग्नहृदयो वाक्यमेतदुवाचः। ततो मूर्ध्ना निपतितं वानरं वानरऋषभः दृष्ट्वैवोद्विग्नहृदयो वाक्यमेतदुवाचः। उत्तिष्ठोत्तिष्ठ कस्मात् त्वं पादयो पतितो मम। उत्तिष्ठोत्तिष्ठ कस्मात् त्वं पादयो पतितो मम। अभयन्ते भवेद्वीर सर्वमेवाभिधीयताम्। स तु विश्वासितस्तेन सुग्रीवेण महात्मना उत्थाय सुमहाप्राज्ञो वाक्यं दधिमुखो ब्रवीत्। नैवृक्ष्यरशसा राजन्न त्वया नापि वालिना वनं निषुष्टपूर्वं हि भक्षितं तच्च वानरैः। येभिः प्रदर्शिताश्चैव वानरा वानरक्षिभिः मधून्यचिन्तयित्वेवान् भक्षयन्ति पिबन्ति च शिष्टमात्रापविध्यन्ति भक्षयन्ति तदा परे। निवार्यमाणास्ते सर्वे भ्रुवौ वै दर्शयन्ति इमे हि संरब्धतरास्तदारैः सम्प्रदर्शिताः वारयन्तो वनात् तस्मात् क्रुद्धैर्वानरपुङ्गवैः। ततस्तैर्बहुभिर्वीरैर्वानरैर्वानरर्षभा संरक्तनयनैः क्रोधाद्धरय प्रविचालिताः। प्राणिभिर्निहता केचिज्जानुभिराहताः प्रकृष्टाश्च यदा कामं देवमार्गं च दर्शिताः। एवमेते हताः शूरास्त्वयि तिष्ठति भर्तरी कृष्णं मधुवनं चैव प्रकामन्तैः प्रवक्ष्यते। एवं विज्ञाप्यमानन्तं सुग्रीवं वानरर्षभम् अपच्यत्तं महाप्राज्ञो लक्ष्मणपरिवीरः। किमयं वानरो राजन् वनपप्रत्युपस्थितः किञ्चार्धमपि निर्दिश्य दुःखितो वाक्यमब्रवीत्। एवमुक्तस्तु सुग्रीवो लक्ष्मणेन महात्मना लक्ष्मणं प्रत्युवाचेदं वाक्यं वाक्यविशारदः। आर्यलक्ष्मणसम्प्राह वीरो दधिमुखः कपिः अङ्गदप्रमुखैर्वीरैर्भक्षितं मधुवानरैः। विचित्य दक्षिणामाशामागतैर्हरिपुङ्गवैः नैषामकृतकृत्यानामीदृशस्यादुपक्रमः। आगतैश्च प्रमदितं यदा मधुवनं हितैः दर्शितं तवनं कृष्णमुपयुक्तं च वानरैः। वनं यादाभिपन्नास्ते साधितं कर्म वानरैः। दृष्टा देवेन सन्देहो न चान्येन हनुमता नह्यन्यः साधने हेतुः कर्मणोऽस्य हनुमतः। कार्यसिद्धिर्मतिश्चैव तस्मिन् वानरपुङ्गवे व्यवसायश्च वीर्यञ्च श्रुतं चापि प्रतिष्ठितं। जाम्बवान् यत्र नेता स्यादङ्गदश्च महाबलः हनुमां चाप्यधिष्ठाता न तस्य गतिरन्यथा। हनुमां चाप्यधिष्ठाता न तस्य गतिरन्यथा। अङ्गदप्रमुखैर्वीरैर्हतं मधुवनं किल।
वारयन्तश्च सहितास्तदा जानुभिराहताः एतदर्धमयं प्राप्तो वक्तुं मधुरवागिह नाम्नाधदिमुखो नाम हरिप्रख्यातविक्रमः दृष्टा सीता महाबाहो सौमित्रे पश्य तत्त्वतः अभिगम्य तदा सर्वे पिबन्ति मधुवानराः न चाप्यदृष्ट्वा वैदेहीं विश्रुता पुरुषर्षभां वनं दत्तवरं दिव्यं दर्शमेयुर्वनौकसः ततः प्रहृष्टो धर्मात्मा लक्ष्मणः सह राघवः श्रुत्वा कर्णसुकां वाणीं सुग्रीववदनाच्युतां प्राहृष्यत वशं रामो लक्ष्मणश्च महाबलः श्रुत्वा दधिमुखस्येदं सुग्रीवस्तु प्रहृष्य च वनपालं पुनर्वाक्यं सुग्रीवप्रत्यभाषत प्रीतोऽस्मि सोऽहं यद्भुक्तं वनन्तये कृतकर्मभिः मर्षितं मर्शनीयं च चेष्टितं कृतकर्मणां यच्छामि शीघ्रं हनुमत्प्रदानान् चाकामृगांस्तान् मृगराजदर्पान् द्रष्टुं कृतार्थान् सह राघवाभ्यां श्रोतुं च सीतादिगमे प्रयत्नं प्रीतिस्पिताक्षौ सम्प्रहृष्टौ कुमारौ दृष्ट्वा सिद्धार्थौ वानराणां च राजा अङ्गैः संहृष्टैः कर्मसिद्धिं विदित्वा बाह्वोरासन्नां सोतिमात्रन्ननन्द प्रीताक्षौ सम्प्रहृष्टौ कुमारो दृष्ट्वा सिद्धार्थौ वानराणां च राजा अङ्गैः संहृष्टैः कर्मसिद्धिं विदित्वा बाह्वोरासन्नां सोतिमात्रन्ननन्द। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 63तमः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। अद 64तमः सर्गः। सुग्रीवेणैव मुक्तस्तु हृष्टो दधिमुखः कपिः राघवं लक्ष्मणं चैव सुग्रीवं शाभ्यवादयत्। सुग्रीवेणैव मुक्तस्तु हृष्टो दधिमुखः कपिः राघवं लक्ष्मणं चैव सुग्रीवं शाभ्यवादयत्। सप्रणम्य च सुग्रीवं राघवौ च महाबलौ वानरैः सहतैः शूरैर्दिवमेवोत्पपातः। स यतैवागतः पूर्वं तदैव त्वरितं गतः निपत्य गगनाद् भूमौ तद्वनं प्रविवेशः। सप्रविष्टो मधुवनं ददर्शि हर्यूधपान् विमदानुत्थितान् सर्वान् मेहमानान् मधुदकम्। सतानुपागमद्वीरो बद्ध्वा करपुटाञ्जलिम् उवाच वचनं श्लक्ष्णमिदं हृष्टवदङ्गदम्। सौम्य रोषो न कर्तव्यो यदेभिरभिवारितः अज्ञानाद् रक्षिभिः क्रोधाद् भवन्तः प्रतिषेधिताः। युवराजस्त्वमेषश्च वनस्याश्च महाबलाम् मौर्क्ष्यात् पूर्वं कृतो दोतस्तं भवान् क्षन्तुमर्हसि। आख्यातं हि मया गत्वा पितृव्यस्य तवानघाम् इहोपयातं सर्वेषामेतासां वानचारिणां। सत्वदागमनं श्रुत्वा सहायभिर्हर्यूधपैः प्रहृष्टो न तुष्टोऽसौ वनं श्रुत्वा प्रदर्शितं। प्रहृष्टो मां पितृव्यस्ते सुग्रीवो वानरेश्वरः शीघ्रं प्रेषय सर्वांस्तानिति होवाच पार्थिवः। श्रुत्वा दधिमुखस्तैतैतद्वचनं श्लक्ष्णमङ्गदः अब्रवीत्तान् हरिश्रेष्ठो वाक्यविशारदः।
शङ्के श्रुतोऽयं वृत्तान्तो रामेण हरियूधपाः तक्षमं नेहनस्तातुं कृते कार्ये परन्तपाः पीत्वा मधु यथा कामं विश्रान्ता वनचारिणः किञ्चेषं गमनं तत्र सुग्रीवो यत्र मे गुरुः सर्वयदा मां वक्ष्यन्ति समेत्य हरियूधपाः तदास्मि कर्ता कर्तव्ये भवद्भिः परवानहं नाज्ञापयितुमीशोऽहं युवराजोऽस्मि यद्यपि अयुक्तं कृतकर्माणो यूयं धर्मयुतं मया ब्रुवतश्चाङ्गदस्त्वैवं श्रुत्वा वचनमव्ययम् प्रवृष्टमनसो वाक्यमिदमूचुर्वनौकसः एवं वक्ष्यति को राजन् प्रभुः सन् वानरर्षभः ऐश्वर्यमदमत्तो हि सर्वोऽहमिति मन्यते तव चेदं सुसुतं सदृशं तव चेदं सुसदृशं वाक्यं नान्यस्य कच्चित् सन्नतिर्हि तवाक्याति भविष्यच्छुभयोग्यताम् सर्वे वयमपि प्राप्ता तत्र गन्तुं कृतक्षणाः स यत्र हरिवीराणां सुग्रीवप्रतिरव्ययः त्वया ह्यनुक्तैर्बहुभिर्नैव शक्यं पदात्पदं क्वचिद्गन्तुं हरिश्रेष्ठभूमः सत्यमिदं तु ते एवं तु वदतां तेषामङ्गदप्रत्यभाषत बाणं गच्छामयुत्युक्त्वा उत्पपातमहीतलात् उत्पतन्तमनोपेतुः सर्वे ते हरियूधपाः कृत्वा काशन्निराकाशं यत्रोत्क्षिप्ता इवाचलाः तेऽम्बरं सोहसोत्पत्य वेगवन्तप्लवङ्गमाः विनदन्तो महानादं घनावातेरिता यथा अङ्गदे समनुप्राप्ते सुग्रीवो वानराधिपः उवाच शोकोपहतं रामं कमललोचनं समाश्वसिः भद्रन्ते दृष्टा देवी न संशयः नागन्तुमिव शक्यन्तैरतीते समये हिनः समत्सकाशमागच्छेत् कृत्ये हि विना पातिते युवराजो महाबाहुः प्लवतां प्रोङ्गदः यदप्यकृतकृत्यानामीदृशस्यादुपक्रमः भवेत् स दीनवदनो भ्रान्तविप्लुतमानसः पितृपैतामहं चैतत्पूर्वकैरभिरक्षितं न मे मधुवनं हन्यादहृष्टप्लवगेश्वरः कौसल्या सुप्रजा रामसमाश्वसिः सुव्रता दृष्टा देवी न सन्देहो न चान्येन हनुमता न ह्यन्यस्कर्मणो हेतुः साधनेस्य हनुमतः अनुमतिः सिद्धिश्च मतिश्च मतिसत्तमा व्यवसायश्च वीर्यञ्च सूर्ये तेज इव ध्रुवं जाम्बवान् यत्र नेता स्यादङ्गदश्च महाबलेश्वरः हनुमान् चाप्यधिष्ठाता न तस्य गतिरन्यथा मावोञ्चित्ता समायुक्तः सम्प्रत्यमितविक्रमः ततः किल शब्दं शुश्रावासन्नमम्बरे हनुमत्कर्मदृष्टानां नद्दताङ्काननौकसां किष्किन्धामुपयातानां सिद्धिं कथयतामिव ततः श्रुत्वा निनादन्तं कपीनां कपिसत्तमः आयताञ्चितलाङ्गूलः सोऽभवद्दृष्टमानसः आजग्मुस्तेऽपि हरयो रामदर्शिनकाङ्क्षिणः अङ्गदं पुरतः कृत्वा हनुमन्तं च वानरं तेऽङ्गदप्रमुखा वीराः प्रवृष्टाश्च मुदान्विताः निपेतुर्हरिराजः समीपे राघवस्य च हनुमां च महाबाहुः प्रणम्य शिरसा ततः नियतामक्षतां देवीं राघवायन्यवेदयतु
निश्चितार्धस्ततस्तस्मिन् सुग्रीवः पवनात्मजे लक्ष्मणप्रीतिमान् प्रीतं बहुमानादवैक्षत प्रीत्या च रममाणोद राघवः परिवीरः बहुमानेन महता हनुमन्तमवैक्षत प्रीत्या च रममाणोद राघवः परिवीरः बहुमानेन महता हनुमन्तमवैक्षत प्रीत्या च रममाणोद राघवः परवीरः बहुमानेन महता हनुमन्तमवैक्षत इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 64तमः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अध 65तमः सर्गः। ततः प्रस्रवणं शैलं ते गत्वा चित्रकाननं प्रणम्य शिरसा रामं लक्ष्मणं च महाबलं। ततः प्रस्रवणं शैलं ते गत्वा चित्रकाननं प्रणम्य शिरसा रामं लक्ष्मणं च महाबलं। युवराजं पुरस्कृत्य सुग्रीवमभिवाद्य च प्रवृत्तिमतसीताया प्रवक्तुमुपचक्रमुः। रावणान्तःपुरे रोदं राक्षसीभिश्च तर्जनं रामे समनुरागञ्च यच्चायं समयकृतः। एतदाख्यान्तिते सर्वे हरयो रामसन्निधौ वैदेहीमक्षतां श्रुत्वा रामस्तोत्तरमब्रवीत्। क्व सीता वर्तते देवी कथञ्च मयि वर्तते एतन्मे सर्वमाख्यात वैदेहीं प्रतिवानराः। रामस्य कथितं श्रुत्वा हरयो रामसन्निधौ चोदयन्ति हनुमन्तं सीतावृत्तान्तकोविदं। श्रुत्वा तु वचनं तेषां हनुमान् मारुतात्मजः प्रणम्य शिरसा देव्यै सीतायै तां दिशं प्रति उवाच वाक्यं वाज्यज्ञः सीताया दर्शनं यथा समुद्रं लङ्घयित्वाहं शतयोजनमायतम् अगच्छं जानकीं सीतां मार्गमाणो दिदृक्षयः। तत्र लङ्केति नगरी रावणस्य दुरात्मनः दक्षिणस्य समुद्रस्य तीरे वसति दक्षिणे। तत्र दृष्टा मया सीता रावणान्तःपुरे सती सन्यस्य त्वयि जीवन्ति राम राम मनोरथम्। दृष्टा मे राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः राक्षसेभिर्विरूपाभिरक्षिता प्रमदावने। दुःखमापद्यते देवी तवा दुःखोचिता सती रावणान्तःपुरे रुद्धा राक्षसेभिः सुरक्षिता। एकवेणीधरा दीना त्वयि चिन्तापरायणा। अरस्यय्या विवर्णाङ्गी पद्मिनी वहिमागमे रावणाद्विनिवृत्तार्धा मर्तव्यकृतनिश्चया। देवी कथञ्चित् काकुस्तत्त्वन्मना मार्गिता मया। इक्ष्वाकुवंशविख्यातिं शनैः कीर्तयता नगां सा मया नरशार्दूलविश्वासमुपपादिता। ततः सम्भाषिता देवी सर्वमर्दं च दर्शिता। रामसुग्रीवसख्यं च श्रुत्वा प्रीतिमुपागता। नियतः समुचाचारो भक्तिशास्यास्तदा त्वयि एवं मया महाभागा दृष्टा जनकनन्दिनी। उग्रेण तपसा युक्ता त्वद्भक्त्या पुरुषर्षभाम् अभिज्ञानं च मे दत्तं यदा वृत्तं तवान्तिके। चित्रकूटे महाप्राज्ञवायसं प्रति राघवां विज्ञाप्यश्च नरव्याघ्रो रामो वायुसुतत्वया। अखिलेनेह युद्धृष्टमिति माह जानकीम् अयं चास्मै प्रदातव्यो यत्नाः सुपरिरक्षितः। ब्रुवता वचनान्वेषं सुग्रीवस्योपशृण्वतः एष चूडामणिः श्रीमान् मया सुपरिरक्षितः।
मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः त्वया प्रणष्टे तिलके तङ्किल स्मर्तुमर्हसि एष निर्यातितः श्रीमान् मया ते वारिसम्भवः एतं दृष्ट्वापमोदिष्ये व्यसने त्वामिवानघा जीवितं धारयिष्यामि मासं दशरथात्मजा ऊर्ध्वं मासान्न जीवेयं रक्षसां वशमागता इति मामब्रवीत् सीता कृशाङ्गी वरवर्णिनी रावणान्तःपुरे रुद्धा मृगीवोत्पुल्ललोचना एतदेव मया ख्यातं सर्वं राघव यध्यताम् सर्वदा सागरजले सन्तारप्रविधीयताम् तौ जाताश्वासौ राजपुत्रौ विदित्वा तच्चाभिज्ञानं राघवाय प्रदायां देव्या चाख्यातं सर्वमेवानुपूर्याद्वाचा सम्पूर्णं वायुपुत्रः सशंस तौ जाताश्वासौ राजपुत्रौ विदित्वा तच्चाभिज्ञानं राघवाय प्रदायां देव्या चाख्यातं सर्वेमेवानुपूर्वाद् वाचा सम्पूर्णं वायुपुत्रः सशंस इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चषष्टितमः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्ताय दुःखक्षयकरो भव। षष्टितमः सर्गः। षष्टितमः सर्गः। एवमुक्तो हनुमता रामो दशरथात्मजः तं मणिं हृदये कृत्वा परुरोदश लक्ष्मणः। एवमुक्तो हनुमता रामो दशरथात्मजः तं मणिं हृदये कृत्वा परुरोदश लक्ष्मणः। तन्तु दृष्ट्वा मणिश्रेष्ठं राघवः शोककर्षितः नेत्राभ्यामश्रुपूर्णाभ्यां सुग्रीवमिदमब्रवीत् यदैव धेनुस्रवति स्नेहाद्वत्सस्य वत्सला तदा मामापि हृदयं मणिरत्नस्य दर्शनात् मणिरत्नमिदं दत्तं वैदेह्या स्वसुरेण मे वधूकाले यदा बद्धमधिकं मूर्ध्निशोभते अयं हि जलसम्भूतो मणिः सज्जनपूजितः यज्ञे परमतुष्टेन दत्तः शक्रेण धीमता इमं दृष्ट्वा मणिश्रेष्ठं यदा तातस्य दर्शनम् अध्यास्म्यवगतः सौम्य वैदेहस्य तदा विभोः अयं हि शोभते तस्याः प्रियाया मूर्ध्नि मे मणिः अस्याद्य दर्शनेनाहं प्राप्तां तामिव चिन्तये किमाह सीता वैदेही ब्रूहि सौम्य पुनः पुनः पिपासुविवतो येन सिञ्चन्ति वाक्यवारिणां यतस्तु किं दुःखतरं यदिमं वारिसम्भवं मणिं पश्यामि सौमित्रे वैदेहीमागतं विना चिरञ्जीवति वैदेही यदि मासं धरिष्यति न जीवेयं क्षणमपि विना तामसि ते क्षणां नयमामपि तं देशं यत्र दृष्टा मम प्रिया न तिष्ठेयं क्षणमपि प्रवृत्तिमुपलभ्य च कथं सा मनुशुश्रोणिभिरुभिरुः सती सदा भयावहानां घोराणां मध्ये तिष्ठति रक्षसां शारदस्तिमिरोन्मुक्तो नूनं चन्द्रविवाम्बुदैः आवृतं वदनं तस्या न विराजति राक्षसैः किमापसीता हनुमं तत्त्वतः कदमाध्यमे कदयाध्यमे एतेन खलु जीविष्ये भेषजेनातुरो यथा मधुरालापा किमाह मम भामिनी मद्विहीना वरारोहा हनुमान् कथयस्व मे
मधुरा मधुरालापा किमाहममुभाविनीं मद्विहीनावरारोह हनुमन् कथयस्व मे। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे षट्षष्टितमः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन् यत्नमास्ताय दुःखक्षयकरो भव। अध सप्तषष्टितमः सर्गः। एवमुक्तस्तु हनुमान् राघवेन महात्मना सीताया भाषितं सर्वं न्यवेदयत राघवे। एवमुक्तस्तु हनुमान् राघवेन महात्मना सीताया भाषितं सर्वं न्यवेदयत राघवे। इदमुक्तवती देवी जानकी पुरुषर्षभा पूर्ववृत्तमविज्ञानं चित्रकूटे यदा तदं सुखसुप्ता त्वया सार्धं जानकी पूर्वमुत्थिता वायसः सहसोपत्य विददारस्तनान्तरे पर्यायेन स सुप्तस्त्वं देव्यङ्के भरताग्रजां पुनश्च किल पक्षीशं देव्या जनयति व्यधां पुनः पुनरुपागम्य विररादवृशङ्किलां ततस्त्वं बोधितस्तस्याः सोनितेन समुक्षितः वायुसेन च तेनैव सततं बाध्यमानया बोधितः किल देव्या त्वं सुखसुप्तः परन्तप तां तु दृष्ट्वा महाबाहो दारितां च स्तनान्तरे आशीविषविवक्रुद्धो निःश्वसन्नभ्यभाषथाः नखाग्रैकेन ते भीरुदारितं तु स्तनान्तरं कक्रीडति सरोषेण पञ्चवक्त्रेण भोगिना निरीक्षमाणः सहसा वायसं समवैक्षतः नखैसरुधिरैस्तीक्ष्णैस्तामेवाभिमुखं स्थितं सुतः किल सचक्रस्य वायसः पततां वरः दरान्तरशरशीघ्रं पवनस्य गतौ समः ततस्तस्मिन्महाबाहो कोपसंवर्तिते क्षणः वायसे त्वं क्रुधा क्रूरां मतिं मतिमतां वरां सदर्भं संस्तराद्गृह्य ब्राह्मास्त्रेण ह्ययोजयः सदीप्त इव कालग्निर्जज्ज्वालाभिमुखः खगं क्षिप्तवास्त्वं प्रदीप्तं हि दर्भन्तं वायसं प्रति ततस्तु वायसं दीप्तः सदर्भोऽनुजगामः सवित्रा च परित्यक्तः सुरैश्च समदर्शिभिः त्रीन् लोकान् सम्परिक्रम्य त्रातारं नाधिगच्छति पुनरेवागतस्तस्त्रस्त्वत्सकाशमरिन्दमां सतन्निपतितं भूमौ शरण्यः शरणागतं वदार्हमपि क्वाकुः स कृपया पर्यपालयः मोघमस्त्रन्न शक्यन्तु कर्तुमित्येव राघव भवांस्तस्याक्षिकाकस्य हिनस्ति स्म सदक्षिणं रामत्वां स नमस्कृत्य राज्ञे दशरथाय च विसृष्टस्तु तदा काकः प्रतिपेदे स्वमालयम् एवमस्त्रविदां श्रेष्ठः सत्त्ववान् शीलवानपि किमर्धमस्त्रं रक्षस्सु न योजयति राघवः न नागानापि गन्धर्वा नासुरा न मरुद्गणाः न च सर्वे रणे शक्ता रामं प्रति समासितुं तस्य वीर्यवतः कश्चिद्यद्यस्ति मयि सम्भ्रमः क्षिप्रं सुनिशितैर्बाणैर्हन्यतां युधि रावणः प्रातुरादेशमाज्ञाय लक्ष्मणो वा परन्तपः स किमर्धं नरो वरो न मां रक्षति राघवः शक्तितौ पुरुषौ व्याघ्रौ वाय्वग्निसमतेजसौ सुराणामपि दर्दर्शौ किमर्धं मामुपेक्षतः ममैव दुष्कृतं किञ्चिन्महदस्ति न संशयः समर्धावपि तौ यन्मान्नावेक्षेते परन्तपौ वैदेह्या वचनं श्रुत्वा करुणं साश्रुभाषितं
पुनरप्यहमार्यां तामिदं वचनमब्रवम् त्वच्चोकविमुखो रामो देवि सत्येन ते शपे रामे दुःखाभिभूते तु लक्ष्मणः परितप्यते कथञ्चिद्भवति दृष्टा न कालः परिशोषितुम् इमं मुहूर्तं दुःखानामन्तं रक्षसि भामिनी ताउबौ नरशार्दूलौ राजपुत्रावनिन्दितौ त्वद्दर्शनकृतोत्साहो लङ्कां भस्मीकरिष्यतः हत्वा च समरे रौद्रं रावणं सह बान्धवम् राघवस्त्वां वरारोहे स्वां पुरीं नयते ध्रुवम् यत्तु रामो विजानीयोदभिज्ञानमनिन्दिते प्रीतिसंजननं तस्य प्रदातन्तुमहर्हसि सा विवेक्ष्य दिशः सर्वा वेण्युद्ग्रदनमुत्तमम् मुक्त्वा वस्त्रात् ददौ मह्यं मणिमेतं महाबला प्रतिगुह्यमणिं दिव्यं तव हेतोरघोद्वः शिरसा तां प्रणम्यार्या महमागमने त्वरे गमने च कृतोत्साहमवेक्ष्य वरवर्णिनीं विवर्धमानं च हि मामुवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पसन्दिग्धभाषिणी ममोत्पतनसम्भ्रान्ता शोकवेगसमाहता हनुमन् सिंहि संकासौ तावुवौ रामलक्ष्मणौ सुग्रीवं च सहामात्यं सर्वान् ब्रूयाह्यनामयम् यदा च स महाबाहुर्मन्तारयति राघवः अस्माद्दुःखाम्बुसंरोधास्त्वं समादातुमर्हसि इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिवस्यनं च ब्रूयास्तु रामस्य गतः समीपं शिवश्च ते द्वास्तु हरिप्रवीरा एतत्तवार्या नृपराजसिंहरीतावच प्राह विषादपूर्वम् एतच्च बुद्ध्वा गदितं मया त्वं श्रद्धस्व सीतां कुशलां समग्राम् एतत्तवार्या नृपराजसिंहसीतावच प्राह विषादपूर्वम् एतच्च बुद्ध्वा गदितं मया त्वं श्रद्धस्व सीतां कुशलां समग्राम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 67तमः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्ताय दुःखक्षयकरो भवां यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु। श्रीरघुनन्दन परब्रह्मणे नमः। ॐ शान्तिः शान्तिः शान्तिः।